ं यं शिनसा देवा गौरीपुत्रं विनायकं भक्तावासं झमरे नित्यं मायुः कामाथसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् त्रित्रियं कृष्णपिङ्गाक्षं कजोत्रं चतुरारकं लम्बोदलं पञ्चमं च धष्टं विखतमेव च सप्तमं विखनराशेन्द्रं धुम्रुवानं तथाष्टकं नवमं बालचन्द्रं च धशमं तु विनायकम् एक एकघशं गणपतिं अौवाथ शं तुकचाननं तुेतानि नामानेत्रिसन्धयं यः पथे नरा नाचाविङ्खनपायं तस्या सा